ओंकारो बिंदु संयुक्तं नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तुभ्यं ओंकाराय नमो नमः। गुरु ब्रह्मा गुरुर्विष्णु गुरुदेव महेश्वर गुरु साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। ध्यानमूलं गुरोर्मूर्ति पूजामूलं गुरोर्पदं मंत्रमूलं गुरोर्वाक्यं मोक्षमूलं गुरोर्कृपा। ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्ति द्वन्द्वातीतं गगनसदृशं तत्त्वम् अस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षीभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। मन्नाथ श्री जगन्नाथ मद्गुरु श्री जगद्गुरु मदात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। जंदारु ब्रह्ममूर्ति प्रणवतनुदरं सर्ववेदान्तसारं भक्तानां कल्पवृक्ष भवजलतरणी सर्वतत्त्वानुतत्त्वं योगीनां हंसतत्त्वं हरिहरनमितं श्रीपति वैष्णवानां शैवानां भैरवश्च पशुपति परमशक्तितत्त्वं च शाक्तं बौद्धानां बुद्धसाक्षात् वृषभजतिवर जैनसिद्धान्तसारं तं देव पातु नित्यं कलिकलुषहरं नीलशैलाधिनाथम्। अथ श्रीमद्भागवत महापुराणं सप्तमस्कन्ध दशमोऽध्यायः। प्रह्लादंकर राज्याभिषेक एवं त्रिपुर दहन कथा। नारायणं नमस्कृत्यं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मूकं करोति वाचालं पंगुं लंघयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम्। निगमो कल्पतरुर्गलितं फलं सुखमुखातमृतं द्रवसंयुतं पिबतं भागवतं रसमालयं मुहुर्मुहुः रसिका भुवि भावुकाः। नारद उवाच भक्तियोगस्य तत्सर्वम् अन्तरायतयार्भकः मन्यमानो हृषीकेशं स्मयमान उवाच। प्रह्लाद उवाच मां प्रलोभयोत्पात्यात् सक्तं कामेषु तैर्वरैः तत्सङ्गभीतो निर्विण्णो मुमुक्षुस्त्वाम् उपाश्रितः। भृत्यलक्षणजिज्ञासुर्भक्तं कामेष्वचोदयत् भवान् संसारबीजेषु हृदयग्रन्थिषु प्रभो। नान्यथा ते खिलगुरो घटेत करुणात्मनः जस्त आशीष आशास्ते न स भृत्य स वै मणिक् आशासानो न वै भृत्य स्वामिन्याशीषात्मनः न स्वामी भृत्यतः स्वाम्यम् इच्छन्यो रातिचाशिषः। अहं तो काम स्वभक्तस्त्वं च साम्यनपाश्रयः नान्यथे हावयोरर्थो राजसेवकयोरिव। यदि राशिसमे कामान् वरांस्त्वं
वरदरसः कामानां हृद्यसंरोहं भवतस्तु वरम्। इन्द्रियाणि मनः प्राण आत्मा धर्मो धृतिर्मतिः श्रीस्तेजस्थस्ति षष्ठी सत्यं यस्य नश्यन्ति जन्मनाम् विमुञ्चति यदा कामान् मानवो मनसि स्थितान् तर्ह्येव पुण्डरीकाक्ष भगवत्पाय कल्पते। नमो भगवते तुभ्यं पुरुषाय महात्मने परये अद्भुत सिंहाय ब्रह्मणे परमात्मने। नृसिंह उवाच नैकान्तिनो मयि जात्विहासीश आशासते मुत्र तदेवद्विधा तथापि मन्वन्तरमेतदत्र दत्तेश्वराणामनुभूत्य भोगान् कथामदीयाजुषमाणप्रियास्त्व मा वेश्य मामात्मनि सन्तमेकं सर्वेषु भूतेष्वधिजज्ञमीशं जजस्व योगेन च कर्महीनम् भोगेन पुण्यं कुशलेन पापं कलैवरं कालजवेन हित्वा कीर्तिं विशुद्धां सुरलोकगीतां विताय मामे शशिमुक्तबन्धः ज एतत्कीर्तयेन्म्यहं त्वया गीतमिदं नरः त्वां च मां च स्मरणकाले कर्मबन्धात् प्रमुच्यते। प्रह्लाद उवाच वरं वरयेतत्ते वरदेशान्महेश्वर जद निन्दत पिता मे त्वां विद्वांस्तेकैश्वरम् विद्धामर्शाशय साक्षात् सर्वलोकगुरुं प्रभुं भ्रातृहेति वृषादृष्टि सद्भक्ते मयि च भवान् तस्मात् पिता मे पूयेत दुरन्तात् दुस्तरात् अघात् कुतस्ते अपाङ्गः सन्दृष्टस्तदा कृपणवत्सल। श्रीभगवानुवाच त्रिः सप्तभिः पिता पूतः पितृभिः सह तेन दत्साधोष्य गृहे जातो भवान् वै कुलपावनः यत्र यत्र च मद्भक्ताः प्रशान्तः समदर्शिनः साधवः समुदाचारास्ते पूयन्त्यपि किकटाः सर्वात्मना न हिंसन्ति भूतग्रामेषु किञ्चन उच्चावचेषु दैत्येन्द्र मद्भावेन गतस्पृहा भवन्ति पुरुषा लोके मद्भक्तास्त्वामनुव्रताः भवान् मे खलुभक्तानां सर्वेषां प्रतिरुपद्रुक् कुरुत्वं प्रेतकार्याणि पितुः पूतश्च सर्वशः मदङ्गस्पर्शनेनाङ्ग लोकानश्यति सुप्रजाः पितृं च स्थानमातिष्ठ यथोक्तं ब्रह्मवादिभिः मया विश्य मनस्तात् कुरु कर्माणि मत्परः। नारद उवाच प्रह्लादोऽपि तथा चक्रे पितुर्यत् साम्प्रदायिकम् यथाह भगवान् राजन् अभिषिक्तो द्विजोत्तमैः प्रसाद सुमुखं दृष्ट्वा ब्रह्मा नरहरिं हरिं स्तुत्वा वाग्भिः पवित्राभिः प्राह देवादिभिर्वृतः। ब्रह्मोवाच देव देवखिलाध्यक्ष भूतभावनपूर्वज दृष्ट्या ते निहतः पापो लोकसन्तापनोऽसुरः जो असौ लब्धवरो मत्तो न बध्यो मम सृष्टिभिः तपोजुग बलोन्नद्धः समस्त निगमानहन् दृष्ट्यस्य तनयः साधुर्महाभागवतोर्भकः त्वया विमोचितो मृत्यार्दृष्ट्वात्मां समतोऽधुना एतद् वपुस्ते भगवन्
ध्यायत प्रदत्तात्मनः सर्वतो गोप्तृसन्त्रासान् मृत्युरोपी जिघांसतः। नृसिंहोवाच मैवं वरोऽसुराणां ते प्रदेह पद्मसंभव वरः क्रूरो निसर्गाणां महिनाम् अमृतं यथा। नारदोवाच इत्युक्त्वा भगवान् राजं तत्रैवान्तर्दधे हरिः अदृश्य सर्वभूतानां पूजितः परमेष्ठिना। ततः सम्पूज्य शिरसा ववन्दे परमेष्ठिनं भवं प्रजापतिं देवान् प्रह्लादो भगवत्पराः। ततः काव्यादिभिः सार्धं मुनिभिः कमलासन दैत्यानां दानवानां च प्रह्लादम् अकरोत्पतिं। प्रतिनन्द्य ततो देवः प्रयुज्य परमाशिष स्वधामनि जजुराजन् ब्रह्मद्यः प्रतिपूजितः। एवं तु पार्षदो विष्णु पुत्रत्वं प्रापितो जिते हृदि स्थितेन हरिणा वैरभावेन तु हतौ। पुनश्च विप्रशापेन राक्षसौ तौ बभूवतु कुम्भकर्ण दशग्रीवौ हतौ तौ रामविक्रमैः शयानैः युधि निर्भिन्न हृदयो रामसायकैः तच्चित्तौ जहतुर्देहं यथा प्राक्तनजन्मने। ताभिहाथ पुनर्जातौ शिशुपालकरुषजौ हरौ वैरानुबन्धेन पश्चातस्ते समीयतुः। येन पूर्वकृतं यत्तत् राजानः कृष्णवैरिणः जौहस्तुन्ते तदात्मानः कीटपेशस्कृतो यथा। येन पूर्वकृतं यत्तत् राजानः कृष्णवैरिणः जहुस्तन्ते तदात्मानः कीटपेशस्कृतो यथा। यथा यथा भगवतो भक्त्या परमया विदा नृपाश्चैद्यादयः साम्यं हरेस्तच्चिन्तया जजुः। आख्यातं सर्वमेतत्ते जन्मां त्वं परिपृष्टवान् दमघोषसुतादीनां हरेः साम्यम् अपि द्विषाम्। एषा ब्रह्मण्यदेवस्य कृष्णस्य च महात्मनः अवतार कथा पुण्या वधो जत्रादिदैत्ययोः। प्रह्लादस्यानुचरितं महाभागवतस्य च भक्तिर्ज्ञानं विरक्तिश्च जातात्म्यं च वै हरेः सर्वस्थित्यप्ययेषस्य गुणकर्मानुवर्णनं परावरेषां स्थानानां कालेन व्यत्ययो महान्। धर्मो भागवतानां च भगवान्येन गम्यते आख्याने अस्मिन् समाम्नात आध्यात्मिकम् अशेषतः। ज एतत्पुण्यमाख्यानं विष्णोर्बीजपबृंहितं कीर्तयेत् श्रद्धया श्रुत्वा कर्मपाशैर्विमुच्यते। एतज्ज आदिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयुथपवधं प्रसदः दैत्यात्मजस्य च सतां प्रवरस्य पुण्यं श्रुत्वानुभावं कुतो भयमेति लोकम्। एतज्ज आदिपुरुषस्य मृगेन्द्रलीलां दैत्येन्द्रयुथपवधं प्रजतः पठेत दैत्यात्मजस्य च सतां प्रवरस्य पुण्यं श्रुत्वानुभावं कुतो भयमेति लोकम्। सुजूयं दुर्लोके बत भूरिभागा लोकं पुराणामुनयो भियन्ति येषां गृहाणां वसतीति साक्षात्
गूढं परं ब्रह्म मनुष्यलिङ्गम् स वा अयं ब्रह्म महद्विमृग्य कैवल्यनिर्वाणसुखानुभूति प्रिय सुहृद्व खलु मातलेय आत्मार्हणीयो विधिकृद्गुरुश्च न यस्य साक्षात् भवपद्मजादिभिः रूपं धिया वस्तुतयोपवर्णितं मौनेन भक्त्योपशमेन पूजित प्रसीदतामेष स सात्वतां पतिः स एष भगवान् राजन् व्यतनोर्विहतं यशः पुरा रुद्रस्य देवस्य मयेनानन्तं वायिनाम् राजोवाच कस्मिन् कर्मणि देवस्य मयोऽहं जगदीशितु यथा चोपचिताकीर्तः कृष्णेन कथ्यताम् कस्मिन् कर्मणि देवस्य मयोऽहं जगदीशितु यथा च उपचिताकीर्तः कृष्णेन कथ्यताम् नारद उवाच निर्जितासुरा देवैर्युध्यनेनोपब्रूहिञ्चैः मायिनां परमाचार्यं मयं शरणमायुः स निर्माय पुरस्त्रीशो हैम्योरोप्ययसीर्विभुः दुर्लक्ष्या पायसंयोगा दुर्वितर्क्य परिच्छदात् ताभिस्ते सुरसेनान्यो लोकां स्त्रीन् शेश्वरान् नृप स्मरन्तो नाशयञ्चक्रुः पूर्ववैरमलक्षिताः ततस्ते शेश्वरा लोका उपास्यादेश्वरं विभो त्राहि नस्तावकान्देव विनष्टास्त्रीं पुरालयैः अथानुगृह्य भगवान् मा भैस्तेति सुरान् विभु शरं धनुषि सन्धाय पुरेस्वस्त्रं व्यमुञ्चत ततोऽग्ने वर्षायिषवो उत्पेतुः सूर्यमण्डलात् यथा मयूखसन्दोहा नादृश्यन्त पुरोजतः तैः सृष्ट्वा व्यसवः सर्वे निपेतु स्म पुरोकस तानानीय महायोगी मयः उपरसे क्षिपत् सिद्धामृतरसस्पष्टा वज्रसारा बहूजसः उत्तस्थूर्मेघदोलना वैद्युता इव ब्रह्मयः विलोक्य भग्नसङ्कल्पं विमनस्कं वृषध्वजं तदायं भगवान् विष्णु स्तोत्रोपयोमकल्पयत् वत्स आसीत् तदा ब्रह्म स्वयं विष्णुरयं हि गौः प्रविश्य त्रिपुरं काले रसकूपामृतं पपो ते सुरा ह्यपि पश्यन्तो न नश्येधन् विमोहिताः तद्विज्ञाय महायोगी रसपालानिदं जगो स्वयं विशोकः शोकार्तान् स्मरन् दैवगतिं च तां देवोऽसुरा नरोऽन्यो वा निवेशेरोऽस्ति कश्चन आत्मनोऽन्यस्वादिष्टं दैवनोऽपि अथासो शक्तिभिः स्वाभिः शम्भो प्राधानिकं ददात् धर्मज्ञानविरक्तुद्धिः ओ विद्या क्रियति क्रियादिभिः रथं सूतं ध्वजं वाहन् धनुर्वर्म शरादिजत् सन्नद्धो रथमास्थाय शरं धनुरुपाददे शरं धनुषि सन्धाय मुहूर्ते अभिजितेश्वरः ददाह तेन दुर्भेद्या हरोथ त्रिपुरो नृप दिवि दुन्दुभयोरेदुर्विमान सपसङ्कुलः देवर्षि पितृसिद्धेशा जयति कुसुमोत्करैः अविकारं जगृहृष्टा नन्दुतुष्टाक्षरो गणः एवं दग्ध्वा पुरस्त्रीष्टो भगवान् पुरोहान् नृप ब्रह्मादिभिः स्तूयमानः सुधाम प्रत्यपद्यत
एवं विधानस्य हरेः स्वमायया विडम्बमानस्य नुलोकमात्मनः विद्याणि गीतान्रोषिवीर्जगद्गुरो लोकान् पुनराप्य अपरं वदामि किम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां सप्तमस्कन्धे युधिष्ठिरनारदसंवादे त्रिपुरविजयो नाम दशमोऽध्यायः। भीमस्यापि रणे भङ्गो गुणे अपि मते भ्रमं जते शुद्धं वशुद्धं वा मम दोष न विद्यते। श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु श्रीकृष्णार्पणमस्तु।